दशकं 10 वैकुण्ठवर्धितबलोदभवत्प्रसादात् अम्बोजयोनिरसृजत् किल देवदेहान् स्तास्नूनि भूर्हमयानि तथा तिरच्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससद्य मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः स्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्दतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेति आदौ रुरोध किल तेन सरुद्रमनामा एकादश ह्वयतया च विभिन्नरूपं रुद्रं विदाय दयिता वनिता च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घा सम्पूर्यमाणभुवनत्रयभीतिचेताः मामा प्रजा सृजत पच्चरमङ्गलायेति आचेष्टतं कमलभूर्भवदीरितात्मा तस्यादसर्गरसिकस्य मरीचिरत्रिः तत्रां गिरा क्रतुमुनिः पुलस्त्यः अंगादजायत भृगुच्च वसिष्ठदक्षौ श्रीनारदच्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्तमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितच्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजानन गणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गविवृद्धिम् अप्राप्नुवंसस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमतदेहमजो विभज्य श्रीपुंसभावमभजन् मनुतद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्तयं स्वं गोविन्दमारुतपुरेश निरुन्दिरोगान् श्रीहरये नमः नारायण अखिल गुरो भगवन् नमस्ते।